अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः वाराणस्यां जातं भव्यं स्वागतम्। अद्य तत्र चतुःसङ्ख्याकानि नूतनानि वन्दे भारत इत्याख्यानि रेलयानानि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तयेदसौ। पर्यटन वाणिज्य क्षेत्रे इतोपि स्यात् समृद्धे। वाराणस्याः प्रवासात् परं बिहार निर्वाचन प्रचारक्रमम् इतोपि तीव्रीकुर्यात् प्रधानमन्त्री। अमितशाहं नीतीशकुमारं समेत्य एनडीए इत्यस्य अथ महासंयुतेः च नेतारः अपि व्यस्ताः भवेयुः तत्र बिहारराज्ये मार्गीय प्रचाराभियाने। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति अंगोला बोत्सवाना देशयोः प्रवासक्रमे भवेत्। देशद्वयेन सह द्विपक्षस्तरीय सम्बन्धाः भवेयुः सुदृढाः। भारतीय राष्ट्रपतेः अफ्रीका महाद्वीपीय देशद्वयस्य एषः प्रथमः ऐतिहासिकः च सिद्ध्येत् प्रवासः। दक्षिण अफ्रीका देशे अनुष्ठास्यमानस्य G20 इत्येतस्य शिखरसम्मेलनस्य बहिष्कारं कृतवान् संयुक्तराज्यामेरिकीयः राष्ट्रपतिः ट्रम्प इत्यसौ। श्वेतकृषकान् आलक्ष्य तत्र दक्षिण अफ्रीका देशे अत्याचारं कारणत्वेन निरूपितवान् असौ। अथ भारत ऑस्ट्रेलिया देशयोः मध्ये क्रिकेट क्रीडायाः 20-20 प्रारूप समन्वितायाः शृङ्खलायाः पञ्चमी अन्तिमा च स्पर्धा अद्य ब्रिस्बेन नगरस्य गाबा इत्याख्ये प्रसिद्धे क्रीडाङ्गणे जायेत स्पर्धा एषा। स्पर्धामेतां विजित्य शृङ्खलां स्वायत्तीकर्तुं प्रयतेत भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने स्वीये संसदीय क्षेत्रे वाराणसी नगरे मार्गीयां जनसभां सम्बोधितवान्। तत्र उपस्थितेन विशालजनसमूहेन प्रधानमन्त्रिणः सोत्साहं स्वागतमपि विहितम्। तदनु प्रधानमन्त्री वाराणसीवासिनाम् अभिवादनमपि स्वीकृतवान्। अद्य तावत् प्रधानमन्त्री तत्र 4 नवीनानि वन्दे भारत इत्याख्यानि रेलयानानि हरितध्वजप्रदर्शन पुरस्सरं प्रवर्तयेत्। एतानि वन्दे भारत इत्याख्यानि रेलयानानि बनारस खजुराहो, लखनऊ सहारनपुर, फिरोजपुर दिल्ली, एर्नाकुलम बेंगलुरु इत्येतेषु मार्गेषु सञ्चालितानि भविष्यन्ति। एतेषु मार्गेषु एतानि रेलयानानि यात्रासमये न्यूनताम् आनिष्यन्ति अथ क्षेत्रीयगतिशीलतामपि संवर्धयिष्यन्ति इति समाकल्यते। बिहार विधानसभायाः द्वितीय चरणगत मतदानस्य आलोके सर्वाणि दलानि प्रचाराभियाने संलग्नानि सन्ति। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी बिहारराज्यस्य भभुआ क्षेत्रे ह्यः निर्वाचनपरां जनसभां सम्बोधितवान्। प्रधानमन्त्री तत्र आरजेडी इत्येतद्दलं विनाशस्य पर्यायत्वेन प्रतिपादितवान्। असौ उक्तवान् यत् कांग्रेस आरजेडी इत्येते दले वञ्चितेभ्यः किं वा निम्नवर्गीयेभ्यः शत्रुत्वेन स्तः इति। प्रधानमन्त्री तावत् तत्र आक्षिप्तवान् यत् राजद कांग्रेस सदृशानि दलानि अवैध प्रवेशकेभ्यः परोक्षरूपेण प्रवेशं प्रदातुं तत्पराणि सन्ति इति। मैं आपको जगाने आया हूं, मैं आपको चेताने आया हूं। इनको, ये कांग्रेस आरजेडी जंगल राज वालों को गलती से भी वोट गया, गलती से भी, तो ये पिछले दरवाजे से घुसपैठियों को भारत की नागरिकता दे देंगे। फिर आदिवासियों के खेतों में, महादलितों, अति पिछड़ों के टोलों में घुसपैठियों का ही बोलबाला होगा। इसलिए मेरी एक बात गांठ बांध लीजिए, आपका एक वोट घुसपैठियों को रोकेगा। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी बिहारराज्यस्य औरंगाबाद स्थले अपि एनडीए इत्येतस्याः दलीयसंयुतेः प्रचारम् अवलम्ब्य
विशालजनसभां सम्बोधितवान्। तत्र असौ महासंयुतिं विरुध्य सवाक्प्रहारं निरूपितवान् यत् कांग्रेस आरजेडी इत्येतयोः दलयोः नेतारः सततं मिथ्याभाषणं कुर्वन्ति। तेन उक्तं यत् महासंयुतेः राजनीतिः वस्तुतः मिथ्याभाषणम् अवलम्ब्य स्थिता इति। आप जानते हैं इन 11 सालों में हमारे जो फौजी भाई बहन हैं, जो निवृत्त फौजी भाई बहन हैं, उनके परिवारों को कितना पैसा मिला है आप अंदाज कर सकते हैं? 1 लाख करोड़ रुपया देश के खजाने से फौजियों के खाते में गए हैं। बताइए, कांग्रेस आरजेडी वाले ये लोग 500 करोड़ का झूठ बोल रहे थे। यही इनकी सच्चाई है, यही इनकी राजनीति झूठ पर ही टिकी हुई है। इसलिए साथियों, जब हम कहते हैं कि बिहार में 1 करोड़ नए रोजगार देंगे, तो देश के बिहार के नौजवानों को हमारी बात पर भरोसा होता है। अद्य अपि तावत् प्रधानमंत्री वाराणस्याः प्रवासात् परं बिहार निर्वाचन प्रचारक्रमम् इतोपि तीव्रीकुर्यात्। अमितशाहं नीतीशकुमारं च समेत्य एनडीए इत्यस्य अथ महासंयुतेः च नेतारः अपि तत्र बिहारराज्ये मार्गीयप्रचाराभियाने व्यस्ताः भवेयुः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या द्वयोः अफ्रीका महाद्वीपीयदेशयोः अंगोला बोत्सवाना इत्येतयोः देशयोः यात्रायां गच्छेत्। तावत् कस्यचन भारतीय राष्ट्रपतेः अंगोला बोत्सवाना देशयोः एषा प्रथमा यात्रा स्यात्। यात्रायाः प्रथमे चरणे राष्ट्रपतिवर्या प्रथमं अंगोलादेशं प्रति गच्छेत्। अनुक्रमं तावत् राष्ट्रपतिवर्या अंगोलादेशेन सह राजनयसम्बन्धानां 40 वर्षाणां सम्पूर्त्यवसरे तत्र स्वतन्त्रतादिवससमारोहे सम्मिलिता भवेत्। अत्रावधौ असौ अंगोलादेशस्य संसदं सम्बोधयेत्। ततः एतस्य मासस्य 11 दिनाङ्के बोत्सवानादेशं प्रति असौ प्रस्थिता स्यात्। केन्द्रीय गृहमंत्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अमितशाहः बिहारराज्यस्य जमुयीस्थले मार्गीयं प्रचारं कुर्वन् जनसभां समबोधयत्। अत्र क्रमे असौ अभिव्यक्तवान् यत् विगतेषु 10 वर्षेषु प्रधानमन्त्री मोदी बिहारराज्ये मार्गाणां, सेतूनां, इथेनॉल इत्येतस्य रसायनस्य यन्त्रागाराणाम् अथ शर्करा यन्त्रागाराणाम् आधारभूतावसंरचनाः स्थापितवान्। असौ इतोपि प्रत्यपादयत् यत् नक्सलवादः अपि सम्प्रति अवसीयते अथ बिहारराज्यं तावत् पूर्णतः विकसितं भूयात्। एतदर्थम् आगामि 5 वर्षाणि विशिष्य अवधानकेन्द्रितानि भवेयुः। अमितशाहेन सबलम् उद्घुष्टं यत् कदापि कथमपि च एतस्मिन् राज्ये अराजकस्थितेः प्रत्यावर्तनं न भविष्यति इति। बिहार विधानसभा निर्वाचनस्य द्वितीयचरणम् अभिलक्ष्य प्रचार प्रसारकर्म सततम् अनुष्ठीयमानमस्ति। विभिन्नदलानां नेतारः द्रुतगत्या प्रचाराभियानानि सम्पादयन्तः सन्ति। पक्षविपक्षसम्बद्धाः सर्वे अपि नेतारः निर्वाचनप्रचारे संलग्नाः। एतस्मिन् क्रमे बांकाक्षेत्रे ह्यः कांग्रेसदलस्य नेता राहुल गान्धी जनसभां सम्बोधयन् उद्घुष्टवान् यत् वयं वाञ्छामः नाम युतकं स्यात् उत वा दूरभाषयन्त्राणि, रेलयानादीनि वा वस्तुतः सर्वाणि एव उपकरणादीनि भारते एव निर्मितानि स्युः अथ विशिष्य एतत्सम्बद्धाः सामग्र्यः बिहारराज्ये एव निर्मिताः भवेयुः इति। हम चाहते हैं कि शर्ट, पैंट, सेलफोन, कैमरा, गाड़ी, ट्रेन सारा का सारा हिंदुस्तान में बने, मेड इन इंडिया हो, और बिहार में बने, मेड इन बिहार हो। आपको देश का मजदूर नहीं होना चाहिए, आपको अपनी कंपनी चलानी चाहिए। प्रधानमंत्री नरेंद्र मोदी कांग्रेसदलमालक्ष्य वाचा परोक्षतः प्रहरन् उक्तवान् यत् 37-अधिक-19-तमे वर्षे वन्दे मातरम् इत्येतस्मात् राष्ट्रगीतात् महत्त्वपूर्णांशानां निष्कासनरूपिणः विभाजनस्य बीजानि कांग्रेसदलेन रोपितानि। अथ च एवंविधा विभाजनकारिणी मानसिकता देशार्थं साम्प्रतमपि आह्वानस्वरूपा अस्ति इति।
प्रधानमन्त्रिणा मोदिना एतद् वक्तव्यं वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य सार्धैकशतवर्षाणां पूर्तिपरस्य वर्षव्यापिनः स्मरणोत्सवस्य आरम्भे पुरस्कृतम्। एतस्मिन् अवसरे प्रधानमन्त्रिणा स्मारकप्रैषचिटिकायाः मुद्रायाः च विमोचनमपि विहितम्। असौ तत्र अवदत् यत् वन्दे मातरम् इत्येतद् गीतं भारतस्य स्वातन्त्र्यसङ्घर्षस्य स्वरत्वेन सिद्धम्, अथ एकैकस्यापि भारतीयस्य भावनाम् एतत् उज्जीवितवत् इति। देशभक्तिप्रेरणायाः प्रतीकभूतं राष्ट्रगीतं वन्दे मातरम् अथ अद्य तावत् ह्यः सार्धैकशतवर्षाणि पूरितवत्। एतम् अवसरविशेषं स्मर्तुं स्मारयितुं च देशे सर्वत्र विविधाः कार्यक्रमाः आयोजिताः अभवन्। एतस्मिन् अवसरे केन्द्रीयगृहमन्त्री अमितशाहः बिहारराज्यस्य पटनानगरे स्वदेशीसङ्कल्पपत्रस्य साहाय्यं स्वीकृत्य शपथं विहितवान्। अथ सहैव देशभक्तिं प्रति स्वीयां प्रतिबद्धतां पुनरपि प्रकटितवान्। गृहमन्त्री उक्तवान् यत् वन्दे मातरम् इत्येवम् उद्घोषः स्वातन्त्र्यघोषणायाः सन्देशः जातः आसीत् इति। असौ उक्तवान् यत् यदा भारतीय हॉकीदलम् ओलिम्पिक् प्रतियोगितायां स्वविजयात् परं सामूहिकरूपेण वन्दे मातरम् इत्येतत् गीतं गायति स्म तदा एव निर्धारितं जातं यत् यदा अपि देशः स्वतन्त्रः भविष्यति तदा देशस्य नाम राष्ट्रस्य एकीकरणाय सेतुस्वरूपं कार्यं गीतमेतत् करिष्यति इति। जापानदेशस्य राजधान्यां नाम टोक्यो नगर्यां भारतीयछात्रैः वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य सार्धैकशतवर्षपूर्तिपरे अवसरविशेषे भव्यसङ्गीतकार्यक्रमस्य आयोजनेन सह गानं विहितम्। एतस्मिन् महत्त्वपूर्णे अवसरे वस्तुतः जापानदेशस्य इण्डिया इण्टर्नेशनल् स्कूल् इन् जापान् अथ ग्लोबल् इण्डियन् इण्टर्नेशनल् स्कूल् इत्येतस्य विद्यालयद्वयस्य छात्राः भागं गृहीतवन्तः। आयोजनमेतत् भारतीयैकतायाः सांस्कृतिकरिक्तभावनायाः च प्रतीकभूतं सिद्धम्। टोक्यो नगर्यां भारतीयछात्राः सगौरवं सभक्ति च वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य गानम् अनुष्ठितवन्तः। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः ट्रम्प इत्यसौ दक्षिणाफ्रीकादेशे अनुष्ठास्यमानस्य G20 इत्येतस्य शिखरसम्मेलनस्य बहिष्कारं कृतवान्। तावत् श्वेतकृषकान् आलक्ष्य तत्र दक्षिणाफ्रीकादेशे अत्याचारम् अत्र कारणत्वेन राष्ट्रपति ट्रम्प इत्यसौ निरूपितवान्। साम्प्रतं क्रीडावार्ता। भारत ऑस्ट्रेलिया देशयोः मध्ये क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायाः शृङ्खलायाः पञ्चमी अन्तिमा च निर्णायिका स्पर्धा अद्य भवेत्। ब्रिस्बेन् नगरस्य गाबा इत्याख्ये प्रसिद्धे क्रीडाङ्गणे स्पर्धा एषा जायेता। तावत् भारतीयं दलं स्पर्धामेतां विजित्य शृङ्खलां सर्वतः स्वायत्तीकर्तुं प्रयतेत। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।